Happy Ganesh Chaturthi to all of you. Today I am going to tell Sri Ganesha Dwadasha Nama Stotram. Nadata Uvacha Pranamya Sirasa Devam Gauri Putram Vinayakam Vaktavasam Smare Nityam Ayukamartha Siddhaye Prathamam Vakratundam Cha एकदन्तं द्वितीयकं तृतीयं कृष्णपिण्डाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवदनं चथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठे नरः न च विघ्नभयं कस्य सर्वसिद्धिफलं प्रभो विद्यार्थी लभते विद्या गणार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी मोक्षमप्नुयात् जपेत् गणपतिस्तोत्रं सर्वेद्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पये तस्य विद्या भवेत् सद्वा गणेशस्य प्रसादतः। Thank you.